श्री आदित्य हृदय स्तोत्रम्। ॐ अस्य श्री आदित्य हृदय स्तोत्रमन्त्रस्य श्री अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता। ॐ बीजं रश्मिमतिरीति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकं निरस्ताशेषविघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैः समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वशवो साध्या ह्यशनो मरुतो मनुः वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः ज्योतिर्गणानां पतै दिनाधिपतै नमः जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदैव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यकवचां घृणिर्मे शीर्षकां पातु सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गस्य पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातु मराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिस्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदा चरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः। सुखस्वप्ने यदा शूरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्यौस्तवान् सप्तसमक्षं हृदये मुदा। सघृणिः सूर्यादित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यां यः पठेन्नरः। तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां। विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा। अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां। दैवतस्य समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यां सनातनां। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यं अक्षयं परमं शिवां। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां। पूज्यस्व विश्वस्वन्तां भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्येष वै भूतां तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यकवचां घृणिर्मे शीर्षकां पातु। सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गस्य पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यां पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातुमराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्री सूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिस्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदाचरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः। सुखस्वप्ने यदा सूरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्यौ स्तवान् सप्तसमक्षं हृदये मुदा। सघृणिः सूर्यादित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यां यः पठेन्नरः। तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां। विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा। अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतस्य समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रु विनाशनं। जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस् द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमोग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्येष वै भूतां तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यकवचां घृणिर्मे शीर्षकां पातु सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातु मराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्री सूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिष्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदाचरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः। सुखस्वप्ने यदा शूरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्यौ स्तवान् सप्तसमक्षं हृदये मुदा। सघृणिः सूर्यादित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यां यः पठेन्नरः। तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां। विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा। अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस् द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदैव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधि तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यकवचं घृणिर्मे शीर्षकां पातु सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातु मराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिस्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदा चरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी। सुखस्वप्ने यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्यौ स्तवान् सप्तसमक्षं हृदये मुदा सघृणिः सूर्यादित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यां यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत् तथा अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैः समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वशवो साध्या ह्यशनो मरुतो मनुः वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः ज्योतिर्गणानां पतै दिनाधिपतै नमः जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फल चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यकवचं घृणिर्मे शीर्षकां पातु सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातु तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातु मराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिस्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदा चरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः। सुखस्वप्ने यदा सूरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्यौ स्तवान् सप्तसमक्षं हृदये मुदा। सघृणिः सूर्यादित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां। विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत् तथा। अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस् द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमोग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामः सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यकवचां घृणिर्मे शीर्षकां पातु सूर्या पातु ललाटकाम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्णांशुर्धरोष्ठमहर्पतिः। दन्तान् पातु जगश्चक्षुः जिह्वां पातु विभावशुः। वक्त्रं पातु सहस्रांशुः चिबुकां पातु शङ्करः। पार्श्वे पातु पतङ्गस्य पृष्ठां पातु प्रभाकरः। कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वंशुमाली नाभिं मे कटिं पातुमराग्रणिः। उरु पातु ग्रहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदमादित्यनामाख्यं कवचं धारयेत् सुधीः। स दीर्घायुः सदा भोगी स्थिरत्सम्पद्विजायते। धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा। आवृतं पुरुषं द्रष्टुं शक्ता भयविह्वलाः। मित्रयन्तोद्भवन्तस्तं तिस्कर्तुं तदक्षमं। विरोधिनस्तु सर्वत्र तदाचरणतत्पराः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सुरराजेति मित्रेति सुमना स्मरन्। पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणासु प्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं। सदा गदाधरस्यापि छेतुं किं च तदक्षयं। तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनी। सुखस्वप्ने यदा सूरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्यौ स्तवान् सप्तसमक्षं हृदये मुदा। सघृणिः सूर्यादित्यस्तपनः सविता रविः। कर्मसाक्षी दिनमणिर्मित्रो भानुविभुर्हरिः। द्वादशैस्तानि नामानि त्रिसन्ध्यां यः पठेन्नरः। तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वः समन्त्रपद्धितां। विज्ञायाष्टाक्षरीमेताम् ओंकारादिजपेत्कृति। मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा। अमन्दविदुषः पुंसु दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः।